हरि ओं नमस्कारः। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। वयं श्रीमदरविन्दस्य जीवनचरितं जानन्तः गच्छन्तः स्मः। आदौ ॐ आनन्दमयि चैतन्यमयि सत्यमयि परमे ॐ नमो भगवते। अस्तु, वयं गतसप्ताहे यदा आङ्ग्लेयाः किमपि नेरारोपणं कृत्वा तस्य उपरि अपराध आरोपणेन तं अरविन्दं कारागारं नीतवन्तः। तत्र वस्तुतः कारागारविषये कारावासकथा इति अत्र प्रमुखघटनाः अनेकाः घटिताः। अतः एव यदि तत्र गमनानन्तरम् अरविन्दः पुनः अन्तः तस्य चिन्तनं प्राचलत्, तत्र विशेष अनुभवाः, तत्र घटनाः, देशचरित्रमेव ततः परिवर्तनं जातमिति वक्तुमपि प्रायः शक्यते। अतः तादृशघटनाः तत्र अभवन्। तत् किमिति वयं मन्दं पश्यन्तः गच्छामः। तत्र कारागारे इतस्ततः अटन् भगवान् तत्र भगवतः विषये चिन्तयति अरविन्दः। किमर्थम् एवम् अभवत्? अहं देशस्य स्वातन्त्र्यम् आनेतुं प्रयत्नं कुर्वन् अस्मि। तस्य कार्यसिद्धेः पर्यन्तम् ईदृशी दुस्थितिः मम न भविष्यति। मां भवान् रक्षति इति मम विश्वासः आसीत्। एतदन्तरे एवं दोषारोपणं कृत्वा सर्वकारः मां बन्धनं कृतवान्। एवं भवति इति मम ऊहापि न आसीत् इति सः एकाकी उपविश्य अरविन्दः चिन्तयति स्म। तदा भगवान् तत्र तस्य एकः विचारः आगतः अस्ति। अन्तस्थः एक आकाशवाणी इव आगत्य प्रतीक्षतां, सर्वं भवानेव अग्रे अवगच्छति। भवान् चिन्तां न करोतु, तदा प्रतीक्षणं करोतु, किं प्रचलति इति परिशीलयतु इति केवलं भगवान् उक्तवान्। तस्य कारावासे तस्य निवासस्य विषये यदि चिन्तनीयम्, अत्यन्त लघु प्रकोष्ठः आसीत्। एका एव तत्र स्थालिका, एकं पात्रम् आसीत्। तत्र अत्यन्त संग्रहेण यदि अस्माभिः चिन्तनीयं चेत् स्थालिकाया तदपि वक्रम् अपि आसीत्। तत् भूमौ सम्यक् स्थिरतया न तिष्ठति स्म सा स्थालिका अपि। तदेव भोजनार्थं तदेव। यदि तस्मिन् यदि किमपि आहारं स्थापयन्ति चेत् तत् खादितुमपि तत् निश्चलं न तिष्ठति। एकहस्तेन सा स्थालिका तत्र गृहीतव्या भवति, अन्यहस्तेन खादनीयं। तादृशम् एकं पात्रं, स्थालीपात्रम्, अपि च एकः चषकः, चषके किञ्चित् जलं। तस्य चषकस्य जलमपि सर्वकार्यस्य अपि तदेव। यदि भोजनादिकं करोति, जलं पातुं जलं यदि आवश्यकं, तस्मादेव स्वीकृत्य चषकादेव स्वीकृत्य जलपानं करणीयं। यदि शौचकार्यं प्रति गन्तव्यं किमपि चेदपि तदेव, अपि च एकमेव आस्तरणं। तदा तस्य अत्यन्त कठिनं जीवनम् आसीत् तत्र श्रीमद् अरविन्दस्य। किन्तु भगवतः विषये यदा सः पृष्टवान् किल,
तत्र किमर्थम् एवम् अभवत् मम इति तदा तु तस्य भगवान् निरीक्षणं करोतु सर्वं तदेव भवति चिन्तां न करोतु इति उक्तवान् इति तत् किम् इति यदि प्रयत्नं ज्ञातुं यदि प्रयत्नं कुर्मः तर्हि तत्र यद्यपि स्थालिकानां पात्रस्य विषये अस्माकं चर्चा जाता तत्र तस्य मनसि विचारः किमासीत् इति इतोपि भयानकं तस्य कारागारजीवनस्य विषये यदि ज्ञातव्यं वृष्टिकाले वृष्टिः अन्यकाले प्रकोष्ठः कथमासीत् इति अन्तः वृष्टिः अपि पतति स्म आतपः अपि भवति स्म तं कारागारे तत्र तथा एव बन्धनं कृतवन्तः तत्र तर्हि पद्मासने उपविश्य ध्यानमग्नः आसीत् अरविन्दः तदा निरीक्षतामिति भगवतः वाणी यद् अन्तः आगतं तस्य अस्तु इति सः निरीक्षणं कृतवान् यदा वयं पूर्वमपि पठितवन्तः तत्र लेले महोदयस्य सकाशात् योगाभ्यासमपि सः कृतवान् इति अतः तदा यदा उपविष्टवान् तस्य एका वाणी श्रुता किं वदति स्म सा वाणी इति किञ्चित् अत्र ज्ञातुं प्रयत्नं कुर्मः हे अरविन्द यदा भवान् स्वातन्त्र्योद्यमे निमग्नः आसीत् तदा बहुवारं ततः दृष्टिं परिवर्तय भवता करणीयं कार्यम् अन्यदस्ति भारतदेशः स्वतन्त्रः भविष्यति एव तत् तथ्यम् एव तत्कार्यं निर्वोढुम् अन्ये नायकाः आगच्छन्ति सन्ति अपि ततोपि बृहत्तरं कार्यं भवता ओढव्यमस्ति भवद्वारा मया साधनीयं कार्यान्तरमेकमस्ति इत्यादिकं मया बहुवारम् उक्तं सकलां मानवजातिम् अज्ञानात् जरामरणभीतिभ्यः च तत्र दूरं नेतव्यं मानवजातिः दूरं नेतव्या अस्ति इत्युक्ते तस्याः तत्र भयं यथा न भवेत् मरणस्य विषये जीवनं कथं तत्र करणीयम् इत्यादि विषये भवता वक्तव्यमस्ति पृथिवी परिवर्तनं तत् यत् करणीयं तत् भवतः तत्र भवतः दायित्वमस्ति अमृतत्वं भूलोके प्रतिष्ठापनीयम् एतत् अस्माभिः स्मर्तव्यम् इम्मोर्टल् इति वदति अमृतम् इत्युक्ते वयं केवलं पानीयम् इत्येव चिन्तयामः अतः संस्कृतशब्दस्य विषये मृत्युः यदा न भवति मृत्युः पारणम् इति विषये किञ्चित् अत्र अस्माभिः मनसि स्थापनीयमस्ति तत् कार्यं साधयितुं भवानेव समर्थः यस्मात् निर्बन्धात् भवान् आगन्तुं न शक्नोति तस्मात् तद्बन्धनं कुरुतम् अतः भवतः स्वातन्त्र्य समर तत्र चक्रे भवान् अस्ति अतः ततः भञ्जयित्वा भवन्तम् अत्र अहम् आनीतवान् किमर्थम् इत्युक्ते एकान्तस्थानं भवतः कृते आवश्यकम् अत्रैव मम जन्म जातम् इत्यपि भगवान् उक्तवान् इति अतः साक्षात् श्रीकृष्णः एव श्रीमद् तत्र अरविन्देन सह वार्तालापं कृतवान् इत्युक्ते सः एव तं परोक्षेण अन्तः वाणीं श्रावितवान् इति इतः अस्माभिः ज्ञातव्यम् अतः अहं पुनः अत्र अवतरामि तदर्थं भवन्तं संसिद्धं कर्तुम् अत्र आनीतवान् वा एतद् अस्माभिः ज्ञातव्यम् अहम् अत्रैव जन्म प्राप्तवान् इत्युक्ते कारागारे एव अतः पुनः अत्रैव मम पुनः जन्म प्राप्तिः भवति अहं पुनः जन्म स्वीकरोमि थ्रू यू इत्युक्ते भवद्वारा अतः भवतः आवश्यकता अस्ति अतः भवन्तं तदर्थं सिद्धं करोमि कर्तुमेव भवन्तम् अत्र आनीतवान् एतत् भवतः शिक्षणम् एव न तु दण्डनम् इतः परम् अन्तर्मुखः भवतु भवान् गो वितिन् कर्तव्यं भवानेव जानाति भवान् इतः यदा मुक्तः भविष्यति तदा एकक्षणमपि अस्मिन् न वत्स्यति
నిశ్చింతో భవ ఇత్యుక్తే భవాన్ బహిః ఆగమిష్యతి ఆగత్య భవతా కిం కరణం ఇత్యాదికం అపి అహమేవ సూచయిష్యామి భవతః జీవనం అహమేవ చాలయామి స్మ భవాన్ కేవలం పరిశీలయతు ఇత్యాదికం అంతః తస్య వాణి తం అరవిందం సూచితా इति अत्र ज्ञायते अस्माभिः। अग्रे वस्तुतः कारागारविषये एव वयं सावधानं प्रायः यदि भागत्रयं भवति चेदपि मन्दं गच्छामः। अत्र अनन्तरं यदा एकवारम् आकाशवाणी एवं तत्र उक्त्वा तत्र वाण्या सा वाणी समाप्ता ततः परं यदा अरविन्दः उत्तिष्ठति तदा यत्र पश्यति तत्र सर्वत्र केवलं वासुदेवस्य एव भगवतः नारायणस्य एव तस्य दर्शनम् अभवत्। एतत् अस्माभिः ज्ञातव्यमस्ति। अत्र सर्वत्रापि तत्र कारागारे तत्र किमपि शलाकाः वा शलाकानां बहिः वा तत्र ये चरन्ति तान् अन्य अपराधिनः वा कमपि आरक्षकं वा आरक्षकभटं वा तत्र कमपि पश्यतु वासुदेवः एव इत्युक्ते अत्र तस्य वासुदेवदर्शनम् अभवत् इति वयम् अद्य ज्ञातवन्तः। एतत् महान् सन्तोषः। अग्रे कथमिति बहु चर्चा अपि भवति। विवेकानन्दः इत्यादि भगवता सह तत्सर्वम् अग्रे पश्यामः। एवं वक्तुं शक्तिः दत्तवती इति श्रीमात्रे धन्यवादान् समर्पयन्ति। सर्वेभ्यः नमः। धन्यवादः। पुनः मिलामः। जयतु जयतु भारतं, जयतु जयतु संस्कृतम्।